सुप्रभातम। सुप्रभातम। जीवं सुप्रभातम। कथं सन्ति? सुप्रभातम। प्रदीप महोदय कुत्र अस्ति? नमो नमः सर्वेभ्यो। सुप्रभातम। सुप्रभातम नमो नमः। सुप्रभातम महोदय। नमो नमः। सुप्रभातम सुप्रभातम। नमो नमः सुप्रभातम। नमो नमः। गुरुवेदाः समागताः। नमो नमः। नमः। स्वागतं। सुप्रभातम। सुप्रभातम्। अस्माकं तत्र अतिथिवैराः समागताः वा? प्रायशः न दृश्यते अत्र। अस्तु, अन्ये ये खलु तत्र भागग्राहिणः ते सर्वेपि समागताः प्रायशः। अस्तु, सुप्रभातम्। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सर्वेभ्यो सर्वाभ्यश्च नमो नमः। अहमस्मि असमप्रान्ततः डॉक्टर सागरिका भट्टाचार्य भवतां सर्वेषां समक्षं सञ्चालिकारूपेण अत्र उपस्थिता अस्मि। लोकभाषा प्रचार समितेः रविवासरीय कार्यक्रमं प्रति भवतां हार्दिकं स्वागतम् अस्ति। अहम् औपचारिकरूपेण अत्र स्वागतं विदधामि। सर्वादौ अस्माकं मध्ये रताजन्ते अस्माकं सर्वेषां शुभास्पदाः लोकभाषा प्रचार समितेः जनककल्पाः मान्याः डॉक्टर सदानंद दीक्षित महाभागाः, तेषां महाभागानां कृते हार्दिकं स्वागतं प्रणामं च व्याहरामि। ततः परं स्वागतं कर्तुम् इच्छामि। अस्माकं मध्ये उपस्थिताः वर्तन्ते अध्यक्षः पदम् अलङ्कुर्वन्तः सन्ति, अलङ्कुर्वत्यः सन्ति। अस्माकं सर्वेषां मान्यवराः प्रोफेसर रुनिमा शर्मा महाभागाः। अहं तासां महाभागानां कृते हार्दिकं स्वागतं विदधामि, प्रणामं च व्याहरामि। ततः परं स्वागतं कर्तुम् इच्छामि अस्माकं मध्ये अद्यतनीय कार्यक्रमस्य मुख्यातिथिरूपेण ये महानुभावाः संस्कृतस्य पण्डितप्रवराः उपस्थिताः वर्तन्ते, मान्याः श्री वत्स देशराज शर्मा महाभागाः। अहं तेषां महाभागानां कृतेपि हार्दिकं स्वागतम् अभिवादनं च व्याहरामि। ततः परं स्वागतं कर्तुम् इच्छामि अस्माकं मध्ये उपस्थिताः भवन्ति गुरुवैराः मान्याः डॉक्टर निरञ्जन साहू महाभागाः, ये प्रत्येकस्मिन् रविवासरे आगत्य अस्माकं ज्ञानवर्धनं कुर्वन्ति। ते महाभागाः अत्र समुपस्थिताः सन्ति। अहं तेषां महाभागानां कृते गुरुवैराणां कृते हार्दिकं स्वागतं वितनोमि, प्रणामं च व्याहरामि।
ततः परम् अहं स्वागतं कर्तुम् इच्छामि। अस्माकं मध्ये रसप्रश्नान् आदाय निरन्तरं समागताः भवन्ति मान्याः डॉक्टर धनञ्जय भञ्ज महाभागाः। तेषां महाभागानां कृतेपि अहं स्वागतं वितरामि ततश्च प्रणामम् अपि वितनोमि। नमो नमः। इतः परम् अहं सारथिकल्पाः ये भवन्ति अस्माकं राष्ट्रीय महासचिववैराः श्रीमन्तः विभूतिनारायणकर महाभागाः तेषां महाभागानां कृतेपि स्वागतं व्याहरामि प्रणामं च वितनोमि नमो नमः अभिवादनं च करोमि। इतः परम् अहं स्वागतं करोमि एकतन्त्रेण अस्माकं मध्ये अद्यतनीयकार्यक्रमस्य ये प्रतिभागिनः वर्तन्ते तेषां सर्वेषां कृते स्वागतं सुस्वागतम्। ततः परं श्रोतारूपेण अत्र ये खलु समासीनाः वर्तन्ते मान्याः ज्येष्ठाः श्रेष्ठाः वरिष्ठाः गरिष्ठाः अस्माकं सर्वेषां पूज्यपादाः येषां मे अत्र समागमने एव अस्माकं कार्यक्रमः सफलीभूतः भवति। अतः तेषां सर्वेषां संस्कृतस्य समुपासकानां कृतेपि तेषां सर्वेषां विद्युत्प्रवराणां कृतेपि एकतन्त्रेण अहं स्वागतं व्याहरामि। इदानीं सङ्कल्पमन्त्रेण कार्यक्रमस्य प्रारम्भं भवतु तदर्थम् अहम् आह्वयामि अत्र सुश्रीः दराक्षसा परवीन महोदया कृपया सङ्कल्पमन्त्रेण कार्यक्रमस्य शुभारम्भं करोतु इति। ॐ नमो नमः। सुप्रभातं नमो नमः। सङ्कल्पमन्त्रः पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतं मातरं संस्कृतस्य अपचार्य नैचक सर्वे त्यजामहे संस्कृते सदा भक्तिः वन्दे संस्कृतं मातरं संस्कृतस्य कृते जीवः संस्कृतस्य कृते मनः आत्मन् आहूते मन्ये वन्दे संस्कृतं मातरं वन्दे संस्कृतं मातरं वन्दे संस्कृतं मातरं नमो नमः। नमो नमः धन्यवादः। इदानीं संस्कृतगीतेन अस्माकं मध्ये अत्र उपस्थिता अस्ति सुश्रीः पायलदास महोदया। अहं सादरं निवेदनं करोमि कृपया स्वपैलायां साधयतु। ॐ नमो नमः। ॐ नमो नमः। वीडियो आन् कृत्वा एव स्वस्य प्रस्तुतिं ददतु। हरि ओं पायल ध्वनिः न आयाति। हरि ओं किञ्चित् स्थानपरिवर्तनं करोतु। स्थानस्य परिवर्तनं करोतु। हरि ओम् सर्वेषां कृते मम अनुरोधः पुनरपि अहं गतदिवसे सूचितवती वीडियो आन् कृत्वा एव स्वस्य प्रस्तुतिं ददतु इति। अस्तु आम् वदतु। भवत्याः ध्वनिः न आयाति पायल। मैम आयति। अस्तु
अरे ध्वनि न श्रूयते वो कश्चित् गायति। तदेव तदेव ध्वनिः न श्रूयते। हरि ओम्। नहीं न कश्चित् गायति। अस्तु, तर्हि एकं कार्यं कुर्मः। तस्याः कृते किञ्चित् समयं दद्मः, सा स्थानं परिवर्तयेत् इति। अस्तु, भवती स्थानपरिवर्तनं करोतु, तावत् पर्यन्तं वयम् अन्यं किमपि पश्यामः। अस्तु, इतः परं काचित् तकनीकी समस्या भवितुम् अर्हति। इतः परं मम ध्वनिः आयाति वा? भवत्यापि ध्वनि कदाचित् कदाचित् कर्तितं भवति, ध्वनि कर्तितः भवति, कदाचित् आगच्छति श्रूयते, सम्यक् न श्रूयते। हाँ वदतु। हा, अधुना मम ध्वनिः आयाति वा? महोदय हाँ आयाति। श्रूयते श्रूयते श्रूयते, वदतु वदतु। अस्तु अस्तु। हा, तर्हि इतः परम् अस्ति कथाकथनम् इति पर्यायः। अस्मिन् पर्याये अत्र उपस्थिता अस्ति सुश्रीः स्वयं प्रज्ञा महाराणा। अहम् अनुरोधं करोमि, कृपया स्वपर्यायं साधयतु। वीडियो आन् कृत्वा एव साधयतु। ओम नमो नमः। सर्वेभ्यो नमो नमः। मम नाम सुश्रीः स्वयंप्रज्ञा महाराणा। अहम् इदानीम् एकं कथां वदामि। कथायाः शीर्षकम् अस्ति शिरोवस्त्रविक्रेता वानराः च। एकः शिरोवस्त्रविक्रेता वनमार्गेण गच्छति स्म। गच्छन् सः श्रान्तः अभवत्, अतः एकस्य वृक्षस्य अधः अस्वपत्। तस्मिन् वृक्षे बहवः चपलाः वानराः वसन्ति स्म। ते अधः आगत्य शिरोवस्त्रविक्रेता स्यूतात् सर्वाः शिरोवस्त्राणि स्वीकृत्य स्वशिरसि अधारयन्। यदा शिरोवस्त्रविक्रेता प्रबुद्धः अभवत्, तदा सः अपश्यत् यत् वानराः तस्य शिरोवस्त्राणि धारयन्ति। सः क्रुद्धः भूत्वा वानरान् नीतवान्, परन्तु कोऽपि लाभः न अभवत्। ततः सः एकम् उपायम् अचिन्तयत्। सः स्वशिरसः शिरोवस्त्रं निष्कास्य भूमौ अक्षिपत्। वानराः तु अनुकरणशीलाः भवन्ति। तस्य अनुकरणं कुर्वन्तः सर्वे वानराः अपि स्वशिरोवस्त्रम् अधः अक्षिपन्। शिरोवस्त्रविक्रेता शीघ्रं सर्वाः शिरोवस्त्राणि एकत्र अकरोत्, स्वमार्गं च अगच्छत्। नमो नमः, धन्यवादः। भूरिशो धन्यवादाः, बहुशो अभिनन्दनम्। मेरा अस्तु, आवाज आ रही है? हाँ, अधुना आयाति। अधुना अहं गीतं गातुम् अनुरोधं करोमि सुश्रीः पायल दास महोदयम्। नमो नमः, सुप्रभातम्। मम अधुना प्रस्तुतिः अस्ति गीतम्। अहम् एकं गीतं प्रस्तौमि। शक्तिसंभृतं युक्तिसंभृतं, शक्तिसंभृतं युक्तिसंभृतं, शक्तियुक्तिसंभृतं भवतु भारतम्, शक्तियुक्तिसंभृतं भवतु भारतम्, शक्तिसंभृतं युक्तिसंभृतं, शक्तिसंभृतं युक्तिसंभृतं, शास्त्रधारकं शस्त्रधारकं,
शस्त्रधारकं शास्त्रधारकं शस्त्रशास्त्रधारकं भवतु भारतं शस्त्रशास्त्रधारकं भवतु भारतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिसंस्कृतं नीतिसंस्कृतं रीतिनीतिसंस्कृतं भवतु भारतं रीतिनीतिसंस्कृतं भवतु भारतं कर्मनैष्टिकं धर्मनैष्टिकं कर्मनैष्टिकं धर्मनैष्टिकं कर्मधर्मनैष्टिकं भवतु भारतं कर्मधर्मनैष्टिकं भवतु भारतं शक्तिसाधकं मुक्तिसाधकं शक्तिसाधकं मुक्तिसाधकं शक्तिमुक्तिसाधकं भवतु भारतं शक्तिमुक्तिसाधकं भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं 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 भवतु भारतं धन्यवादः बहु उत्तमं बहु शोभनं में भवतु भारतं सत्यमेव अस्माकं में देश अस्ति पुण्यतीर्थवदेव अत्र भवतु भारतं में भवतु संस्कृतं लसतु संस्कृतं विकसतु संस्कृतम् इति अस्तु धन्यवादः नमो नमः धन्यवादः नमो नमः नमो नमः नमो नमः सम्प्रति समाचार पठनमिति पैरायः विद्यते अस्मिन् पैराये अत्र प्रवाचकरूपेण अस्माकं मध्ये समुपस्थितः अस्ति श्री विश्वेश्वर पाण्डेय महोदयः अहं सविनयम् अनुरोधं करोमि कृपया स्वपैरायं साधयतु ओम नमो नमः सुप्रभातम् रविवासरीय साप्ताहिक वार्तायां वताम्य सर्वेषां स्वागतमस्ति अहमस्मि प्रवाचकः विश्वेश्वर पाण्डेयः आदौ प्रमुखवार्ताः प्रधानमन्त्रिणः न्यूजीलैंड देशयात्रा INS महेन्द्रगिरि मेघवाल मानसून सत्रं रेल मंत्रालयस्य कवच परियोजना कैलाश मानसरोवर यात्रा फीफा अधुना विस्तरेण प्रधानमन्त्री नरेन्द्र मोदी न्यूजीलैंड देशयात्रा प्रधानमन्त्री नरेन्द्र मोदी अद्य ऑकलैंड नगरे न्यूजीलैंड देशस्य प्रधानमन्त्रिणा क्रिस्टोफर लक्सन इत्यनेन सह द्विपक्षीय वार्तां कुर्वन् अस्ति उभौ नेतारौ व्यापार वाणिज्य रक्षा क्षेत्रेषु द्विपक्षीय सम्बन्धानां सर्वेषां पक्षाणां समीक्षां करिष्यत् प्रधानमन्त्री मोदी प्रमुखैः उद्योगपतिभिः क्रीडा क्षेत्रस्य विशिष्ट व्यक्तिभिश्च सह अपि संवादं करिष्यति उभयदेशयोः मध्ये सुदृढजनसम्बन्धानां प्रतीकरूपेण असौ अद्य न्यूजीलैंड देशे विशालं प्रवासी भारतीय सम्मेलनम् अपि सम्बोधयिष्यति प्रधानमन्त्री मोदी ऑस्ट्रेलिया इंडोनेशिया देशयोः सफल यात्रानन्तरं स्वीय त्रिराष्ट्रयात्रायाः तृतीयम् अन्तिमं च चरणम् उपेत्य ह्यः ऑकलैंड नगरं सम्प्राप्तवान् न्यूजीलैंड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन विमानस्थानके प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतं कृतवान् भारतीय समुदायस्य बहवः सदस्याः अपि तस्य हार्दिकं स्वागतं कृतवन्तः प्रधानमन्त्री मोदी न्यूजीलैंड देशे स्थितान् प्रवासी भारतीयान् भारतस्य समृद्ध सांस्कृतिकारिक्थस्य निरन्तरं संरक्षणाय प्रशंसितवान् सामाजिक संचार पटले प्रकाशिते एकस्मिन् सन्देशे असौ स्वागत समारोहे प्रस्तुतानां सांस्कृतिक कार्यक्रमाणाम् अपि प्रशंसाम् अकरोत् INS महेन्द्रगिरि भारतीय नौसेना अद्य आन्ध्रप्रदेशस्य विशाखापत्तनम नगरे स्वीय षष्ठं प्रोजेक्ट 17A इत्यस्य अन्तर्गतं स्वदेशी निर्मितं युद्धपोतं INS महेन्द्रगिरिः F-38 इति पूर्वी नौसेना दले समावेशयिष्यति अस्य समारोहस्य अध्यक्षतां रक्षामन्त्री राजनाथ सिंहः करिष्यति अयं समारोहः भारतस्य रक्षाक्षेत्रे आत्मनिर्भरतायाः तथा स्वदेशी युद्धपोत निर्माणस्य दिशि अन्यत् महत्वपूर्णं सोपानं भविष्यति समावेशन समारोहस्य पूर्वसन्ध्यायां विशाखापत्तनम नगरे आयोजिते बराखाना इत्येतस्मिन् भोजकार्यक्रमे नौसैनिकान् सम्बोधयन् रक्षामन्त्री राजनाथ सिंहः हिंद महासागर क्षेत्रे शान्तेः स्थैर्यस्य च प्रमुख संरक्षकरूपेण भारतस्य भूमिकां पुनः प्रतिपादितवान् असौ परिवर्तमानं वैश्विक सुरक्षा परिदृश्यं दृष्ट्वा राष्ट्रस्य सामुद्रिक हितानां संरक्षणाय तथा त्रिवार्णिक ध्वजस्य गौरवरक्षणाय
भारतीय नौसेनायाः योगदानस्य प्रशंसाम् अकरोत्। भारतं हिंद महासागर प्रदेशस्य प्रमुखम् उत्तरदायी राष्ट्रम् इति प्रतिपादयन् रक्षामन्त्री अवदत् यत् अस्मिन् प्रदेशे शान्तेः स्थैर्यस्य तथा सुरक्षित सामुद्रिक पर्यावरणस्य संरक्षणं भारतस्य उत्तरदायित्वम् अस्ति। मेघवाल मानसून सत्रम् संसदीय कार्य राज्य मंत्री अर्जुन राम मेघवालः सहैव डॉक्टर एल मुरुगन इत्येतौ अद्य संसद भवन परिसरे आगामिनः वर्षाकालीन सत्रस्य सज्जतायाः विस्तृत समीक्षां कृतवन्तौ। संसदः इदं महत्वपूर्णं सत्रम् अस्मिन्नेव मासे 20 दिनाङ्कादारभ्य आगस्ट मासस्य 13 दिनाङ्कं यावत् प्रचलिष्यति। सामाजिक सञ्जालीय तन्त्रांशे सूचयन् श्री मेघवालः अवदत् यत् अस्मिन् अवसरे आगामी सत्रे प्रस्तुतिकरणाय निर्धारितानां प्रमुखाणां वैधानिक कार्याणां सूक्ष्मा समीक्षा विहिताः। सहै सत्रस्य सुचारु सञ्चालनाय सम्बन्धितेभ्यः अधिकारिभ्यः आवश्यकाः दिशानिर्देशाः अपि प्रतिष्ठाः। रेल मंत्रालयस्य कवच परियोजना भारतीय रेल मंत्रालयेन उत्तर रेल मंडलस्य 80+ किलोमीटर मितेषु दीर्घेषु रेल मार्गेषु स्वदेशीय रेल सुरक्षा प्रणाल्याः कवच इत्यस्य कार्यान्वयनाय 200 कोटि रूप्यकाणां स्वीकृतिः प्रदत्ता। अस्याः परियोजनायाः उद्देश्यः रेल सुरक्षायाः परिचालन दक्षतायाश्च अभिवृद्धिः अस्ति। अस्याः योजनायाः लक्ष्यम् अधिक जनसंकुलेषु तथा रणनीतिकदृष्ट्या महत्वपूर्णेषु रेल मार्गेषु स्वदेशी सुरक्षा प्रणाल्याः विस्तारः अस्ति। कैलास मानसरोवर यात्रा कैलास मानसरोवर यात्रायै तीर्थयात्रिणां प्रथमं दलं ह्यः उत्तराखण्ड राज्यस्य पिथौरागढ़ मण्डलस्य लिपुलेख मार्गेण चीन देशे प्रविष्टवान्। सर्वान् आवश्यकान् प्रवासान् सीमा औपचारिकतां च समाप्य ITBP इति भारत तिब्बत सीमा आरक्षकस्य अधिकारिणः सीमायां स्थितेभ्यः चीन देशस्य अधिकारिभ्यः यात्रिणां समूहं समर्पितवन्तः। फीफा विश्वकप क्रीडायां स्पेन देशेन गतरात्रौ संयुक्त राज्य अमेरिका देशस्य इंग्लवुड नगरस्य लॉस एंजलिस क्रीडाङ्गणे द्वितीयोपगुपान्त्यचक्रे बेल्जियम देशं 2-1 अंकैः पराजित्य उपान्त्यचक्रे स्वस्थानं सुनिश्चितम् अकरोत्। इतः पूर्वं बोस्टन नगरे प्रथमे प्रगुपान्त्यचक्रे फ्रांस देशेन मोरक्को देशस्य उपरि 2-0 इत्याङ्के विजित्य उपान्त्यचक्रे प्रविष्टम्। अवशिष्टायां प्रगुपान्त्यक्रीडायाम् अद्य रात्रौ मयामी गार्डन्स इत्यत्र नॉर्वे देशः इंग्लैंड देशं सम्मुखीकरिष्यति। क्रीडायाः आरम्भः भारतीय समयानुसारं प्रातः 2:30 भविष्यति। अर्जेंटीना श्वः कैन्सस सिटी इत्यत्र चतुर्थे प्रगुपान्त्यचक्रे स्विट्जरलैंड देशं सम्मुखीकरिष्यति। अस्तु, अद्य वार्ता अत्रैव समाप्यते। पुनरपि आगामी रविवासरे नूतनाः वार्ताः उपादाय आगमिष्यामः। भवतु तावत् शुभं मङ्गलम्। नमो नमः। इदानीमेव तत्र अर्जेंटीना देशः जीतः सञ्जातः फिफा वर्ल्ड कप मध्ये। इदानीं अहं साक्षात् पश्यन् आसम्। तत्र इदानीं तु अर्जेंटीना देशः जीतः। अस्तु, भूरिशो धन्यवादाः। बहु सुन्दरम् एवम् अनुभूयते किं साक्षात् वयं समाचारं शृणुमः दूरदर्शने एव। अस्तु, भूरिशो धन्यवादाः। सम्प्रति अस्माकं मध्ये गर्भपैरायः विद्यते। सम्प्रति पैरायः अस्ति विदुषां भाषणम् इति पैरायः। अस्मिन् पैराये अस्माकं मध्ये राजन्ते मुख्यातिथिरूपेण अद्य श्री वत्स देशराज शर्मा महाभागाः। वयं जानीमः भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा इति। तन्मध्ये अस्माकं कार्यमपि वर्तते। वस्तुतः वयं मनुजाः वयं सर्वेपि अत्र कार्यनिमित्तमेव मनुष्यजीवनं धारयन्तः स्मः। अतः वयं सर्वेपि संस्कृतस्य संस्कृतेः च उन्नति साधनाय विकासाय प्रवर्धनाय निरन्तरं कार्यरताः स्मः। अत्र ये खलु अद्य अस्माकं मध्ये रराजन्ते मान्यवैराः श्रेष्ठवैराः श्री वत्स देशराज शर्मा महाभागाः। महाभागानां परिचयम् अहं किं ददामि। वस्तुतः महाभागाः समग्रे भारते, न केवलं समग्रे भारते अपितु विश्वप्राङ्गणे एव
संस्कृतस्य विकासाय संस्कृतस्य अंकुराय तत्र बद्धपरिकराः सन्ति। महाभागाः वैदिकगणः इति विश्वस्तरीयः संस्था विद्यते। तस्याः संस्थाः संस्थापकः वर्तन्ते। पुनश्च अध्यक्षपदमपि अलङ्कुर्वन्तः सन्ति। महाभागाः लेखकारः, ग्रन्थकारः, पुनश्च तत्र नाट्यकारः, काव्यकारः, आशुकवि अपि विद्यते। अतः वयं सर्वेपि अद्य महाभागानां श्रीमुखारविन्दात् श्रीवचनं शृणुमः। महाभागानां जीवनं अत्यन्त प्रशंसामूलकं वर्तते। वयं सर्वेपि अद्य महाभागानां पक्षतः वयं संस्कृतस्य निमित्तं ज्ञानमयं तत्र वचनं श्रोतुम् इष्टकामाः। तदर्थम् अहं सविनयम् अनुरोधं करोमि, कृपया स्वश्रीवचनैः अस्माकं कृते उपकारं कुर्वन्तु इति। ओम नमो नमः। हरि ओम। ध्वनि श्रूयते वा? आमां श्रूयते मन्यः। नमस्कारः। ओम श्री गणेशाय नमः। श्री गुरुचरणकमलेभ्यो नमः। ओम बालारचिताय विद्महे कामेश्वराय धीमहि तन्नो देव प्रचोदयात्। लोकभाषा प्रचार समित्याः आयोजनेन सम्पन्नेऽस्मिन् स्नेहमेलन कार्यक्रमे समुपस्थितान् समितेः संस्थापकं परमादरणीयं डॉक्टर सदानंद दीक्षित महाभागं, राष्ट्रीय महासचिवं श्री विभूति नारायणकर महाभागं, अस्य कार्यक्रमस्य अध्यक्षतां वहन्तीं प्रोफेसर रुणिमा शर्मा महाभागं, स्वैः सरसैः प्रश्नैः छात्राणां ज्ञानवर्धनं कुर्वन्तं श्री धनंजय भंज महाभागं, तथा शारदारूपिणीं ज्येष्ठ भगिनीं डॉक्टर सागरिका भट्टाचार्य महाभागां, ययाः सुन्दरस्य सञ्चालनस्य माध्यमेन अयं कार्यक्रमः सफलतां प्रवर्तते। सर्वान् माननीयान् सादरं प्रणमामि। अद्य भगवान् भुवनभास्करस्य रविवासरः वर्तते। किंचिद विचारान् निवेदितुम् अवसरः प्रदत्तः, तस्मात् अहं धन्योऽस्मि। यतो हि ज्योतिषशास्त्र विषये स्वकीयान् किंचित् विचारान् मया अत्र स्थापनीयं वर्तते। क्रमेण स्थापयामि। पूर्वं संकल्पमन्त्र तत्र प्रवीण महोदयाः प्रस्तुतिवती वा? प्रवीण महोदयाः, अस्माकं सनातन संस्कृतिः संकल्पेन कार्यस्य सिद्धिः न भवति। प्रवीण महोदय सुष्ठुतया अस्य कार्यक्रमस्य संकल्पमन्त्रं सा प्रस्तुतवती। पुनः पायल देवी साधुतया स्वप्रस्तुतिं गीतमाध्यमेन प्रस्तुतवती। तेभिः साधुवादः। कथाकथनं या प्रस्तुतवती सा तु स्वयमेव प्रज्ञावती वर्तते। प्रज्ञा एव नाम तस्याः। सा तु स्वयमेव प्रज्ञावती वर्तते। भगवती शारदा देव्याः साक्षात् सा स्वरूपा वर्तते। तैः अपि शुभकामना। पुनः तत्र विश्वेश्वर पाण्डे महाभागानामपि अत्यन्तं श्लाघनीयं प्रस्तुतिः आसीत्। वयं साक्षात् पश्यन् स्मः यथा डीडी न्यूज़ मध्ये वयं दूरदर्शन मध्ये स्थिताः। अस्तु, अग्रे गच्छामः। अधुना
पद्येन स्ववक्तव्यस्य प्रस्तावनां कृत्वा स्वविषयं भवत्समीपे निवेदयामि। अवधानेन शृण्वन्तु। वन्दे दीक्षितसदानन्दसुधियम् वन्दे दीक्षितसदानन्दसुधियम् संस्थापकं सादरम् वन्दे दीक्षितसदानन्दसुधियम् संस्थापकं सादरम् वन्दे श्रीविभूतिं महासचिवरम् वन्दे श्रीविभूतिं महासचिवरम् राष्ट्रस्य सेवाव्रतम् वन्दे श्रीविभूतिं महासचिवरम् राष्ट्रस्य सेवाव्रतम्। अध्यक्षा महोदयाः, रौण्यः मया रौण्या पदं स्थापिता। रौण्या सभया विराजितमिदम् रौण्याः सभया विराजितमिदम् भञ्जं च विद्वत्तमम्। रसप्रश्नाः ये प्रस्तूयन्ते प्रतिदिनं। रौण्याः सभया विराजितमिदम् भञ्जं च विद्वत्तमम् वन्दे सागरिकां सरस्वतीमिव वन्दे सागरिकां सरस्वतीमिव वक्ष्येऽथ ज्योतिकथाम्। अहं साक्षात् निर्दिष्टो अस्मि कि मया ज्योतिषविषयम् अधिकृत्य किमपि इत्यत्र उपस्थापनीयम्। तस्मात् वन्दे सागरिकां सरस्वतीमिव वक्ष्येऽथ ज्योतिकथाम्। ज्योतिः कथाम्, ज्योतिषशास्त्रस्य कथां, ज्योतिषशास्त्रस्य विषयान् इत्यत्र स्थापयामि क्रमेण। भवतु, इदानीं विषयोपरि चलामः। ध्वनिः सम्यक्तया श्रूयते खलु? आमां श्रूयते श्रूयते। एवं, धन्यवादः। भारतीयसंस्कृतेः प्राचीनविद्यासु ज्योतिषशास्त्रं महत्त्वपूर्णं शास्त्रमस्ति। एतत् वेदस्य नेत्रमिति प्रसिद्धं। ज्योतिषशास्त्रे ज्योतिषशास्त्रस्य माध्यमेन कालस्य, ग्रहाणां, नक्षत्राणां, तिथीनां च यथार्थं ज्ञानं प्राप्यते। एतत् शास्त्रं केवलं ग्रहविचारस्य विषयः नास्ति, अपि तु मानवजीवनस्य मार्गदर्शकमपि अस्ति। अस्य सहायेन धार्मिककार्याणि, सामाजिककार्याणि, दैनिकजीवनस्य विविधव्यवहारश्च सम्यक् प्रकारेण सम्पादितुं शक्यन्ते। अतः प्राचीनकालादारभ्य अद्य पर्यन्तं ज्योतिषशास्त्रस्य विशेषं महत्त्वं विद्यते। अस्माकं ज्योतिषशास्त्रसामान्यविषयं नास्ति। अयं वेदनारायणस्य साक्षात् चक्षुरेव वर्तते। विना ज्योतिषशास्त्रं भगवान् वेदनारायणः अपि द्रष्टुं न शक्यते। नारायणस्य साक्षात् एषा दृष्टि, ज्योतिषमयनं चक्षु। ज्योतिषशास्त्रस्य किञ्चित् विषयं, किञ्चित् स्वरूपं पश्यामः। ज्योतिषशास्त्रं वेदाङ्गेषु एकम् अत्यन्तं महत्त्वपूर्णं वेदाङ्गम् अस्ति। अस्य मुख्यविषयः ग्रहाणां, नक्षत्राणां, राशीनां, कालस्य च
अध्ययनमस्ति। अस्मिन् शास्त्रे सूर्यस्य, चन्द्रस्य, अन्येषां ग्रहाणां च गतिः, तेषां परस्परसम्बन्धः, पृथिव्यां तेषां प्रभावश्च विविच्यते नाम वर्ण्यते। ज्योतिषशास्त्रस्य त्रयः प्रमुखाः विभागाः सन्ति: सिद्धान्तः, संहिता, होरा इति। सिद्धान्तभागे ग्रहाणां तथा खगोलविषयकं ज्ञानं वर्ण्यते। संहिताभागे वर्षा ऋतवः, देशकालविचारः तथा विविधा लौकिकविषयाः निरूप्यन्ते। होराशास्त्रे जन्मकुण्डली, दशा, गोचरः, मुहूर्तः इत्यादीनां विचारः क्रियते। एवं ज्योतिषशास्त्रं गणितस्य, खगोलशास्त्रस्य, कालगणनायाश्च समन्वितं प्राचीनं विज्ञानम् अस्ति। एतत् केवलं भविष्यविचारस्य शास्त्रं न, अपितु कालज्ञानस्य तथा जीवनमार्गदर्शनस्य महत्त्वपूर्णम् आधारः अस्ति। इदानीं भारतीयसंस्कृतौ ज्योतिषशास्त्रस्य स्थानं पश्यामः। अस्माकं भारतीयसंस्कृतौ ज्योतिषशास्त्रस्य विशिष्टं स्थानम् अस्ति। प्राचीनकालादेव अस्य शास्त्रस्य अध्ययनम् आदरपूर्वकं क्रियते स्म। महर्षयः अस्य विकासाय महान् योगदानम् अदत्। वेदेषु, पुराणेषु, स्मृतिग्रन्थेषु च ज्योतिषशास्त्रस्य विशेषः उपयोगः दृश्यते। यथा यज्ञः, विवाह, उपनयनं, गृहप्रवेशः, देवप्रतिष्ठा, यात्रारम्भ इत्यादीनां शुभकार्याणां कृते मुहूर्तनिर्णयः ज्योतिषशास्त्रस्य आधारेण क्रियते। तिथिः, वारः, नक्षत्रं, योगः, करणम् इत्यादीनां विचारः अपि अस्य शास्त्रस्य महत्त्वपूर्णम् अङ्गम् अस्ति। पर्वोत्सवानां निर्धारणे, व्रतानां पालनकाले, ग्रहनिर्णये, कालगणनायां च ज्योतिषशास्त्रस्य महत्त्वपूर्ण भूमिका वर्तते। अतः भारतीयसंस्कृतेः संरक्षणे, धार्मिकपरम्पराणां पालनाय, समाजस्य सुव्यवस्थायै च ज्योतिषशास्त्रम् अद्यापि महत्त्वपूर्णं स्थानं धारयति। इदानीं ज्योतिषशास्त्रस्य व्यावहारिकमहत्त्वं पश्यामः। अस्माकं ज्योतिषशास्त्रस्य व्यावहारिकमहत्त्वं कीदृशी वर्तते? अस्माकं ज्योतिषशास्त्रस्य महत्त्वं केवलं ग्रन्थेषु न दृश्यते, अपितु दैनिकजीवने अपि अनुभवायते। मनुष्यः स्वस्य विविधकार्याणि सम्यक् समये कर्तुम् इच्छति। तस्मिन् विषये ज्योतिषशास्त्रं मार्गदर्शनं करोति। शुभकार्येषु मुहूर्तनिर्णयः, यात्रायाः आरम्भः, गृहनिर्माणं, गृहप्रवेशः, विवाहः, नामकरणम्, उपनयनम् इत्यादयः कार्याः ज्योतिषशास्त्रस्य निर्देशानुसारं क्रियमाणाः शुभफलप्रदा भवन्ति इति अस्माकं भारतीयज्ञानपरम्परा अस्ति। अस्माकं ये कृषकाः अस्ति ते अपि ऋतूनां परिवर्तनं, वर्षायाः संभावना, कृषिकर्मणः अनुकूलः कालः इत्यादीन् ज्ञातुं कालगणनायाः उपयोगं कुर्वन्ति। धार्मिककार्येषु तिथे, नक्षत्रस्य, योगस्य, करणस्य च विचारः अनिवार्यः मन्यते।
एवं ज्योतिषशास्त्रं समयस्य सदुपयोगं, कार्याणां योजनां, धार्मिकपरम्पराणां पालनं च सुकरं करोति, सरलीतया करोति। अतः अस्य व्यावहारिकमहत्त्वं सर्वेषां जीवनेषु अस्माभिः स्पष्टतया दृश्यते। अस्माकं ज्योतिषशास्त्रस्य वैज्ञानिकदृष्ट्या महत्त्वम् अस्ति। सम्प्रति तु सर्वत्रमेव वैज्ञानिकमहत्त्वं स्थापनीयं भवति, नो चेत् तु महती समस्या भवति। सर्वत्र एव वैज्ञानिकता स्थापनीया एव, एतादृशी वर्तमाने स्थितिः दरीदृश्यते। ज्योतिषशास्त्रस्य आधारः सूक्ष्मा कालगणना तथा ग्रहाणां गतिविचारः अस्ति। अतः अस्य गणितेन खगोलशास्त्रेण च घनिष्ठः सम्बन्धः विद्यते। प्राचीनभारतीय विद्वांसः ग्रहाणां गतिः, सूर्यचन्द्रयोः उदयास्तमयोः ग्रहणकालं, ऋतुपरिवर्तनं च सूक्ष्मतया निरीक्ष्य तेषां गणनापद्धतिं निर्मितवन्तः। अस्माकं ये पूर्वाचार्याः सन्ति। अस्मिन् शास्त्रे दिवसानां, मासानां, ऋतूनां, अयनयोः, संवत्सरस्य च यथार्थकालगणना क्रियते। एषा कालगणना धार्मिकेषु, कृषिकर्मणि, पर्वोत्सवेषु तथा सामाजिकजीवने अत्यन्तोपयोगिनी भवति। ज्योतिषशास्त्रस्य अध्ययनं मनुष्ये निरीक्षणशक्ति, गणनाकौशलं, समयपालनस्य महत्त्वं बोधं च जनयति। अतः एतत् केवलं परम्परागतं शास्त्रं न, अपि तु गणितस्य, खगोलविज्ञानस्य, कालविज्ञानस्य च समन्वितं ज्ञानरूपम् अस्ति। एवं वैज्ञानिकदृष्ट्यापि ज्योतिषशास्त्रं भारतीयज्ञानपरम्परायाः एकं महत्त्वपूर्णम् अङ्गम् इति स्वीकर्तुं शक्यते। इदानीम् अस्माकं मनसि जिज्ञासा समुत्पद्यते, ज्योतिषशास्त्ररूपं दिव्यं ज्ञानं प्राप्तुं प्रारम्भे हि कस्मात् ग्रन्थात् अध्ययनं कर्तव्यमिति, अथवा कः ग्रन्थः अस्य ज्ञानस्य अधिगमाय प्रथमः आधारः भवितुम् अर्हति इत्यत्र एकः शब्दः अधिगमाय। ये जनाः शिक्षाशास्त्रीय कुर्वाणाः सन्ति वा सम्प्रति शिक्षाशास्त्री पाठ्यक्रमे संलग्नाः सन्ति, ते जानन्ति अधिगम इति, अधिगमाय भवतु। तर्हि प्रस्तूयते बृहद् अवकराचक्र ग्रन्थस्य सामान्यपरिचयः। बृहद् अवकराचक्रं ज्योतिषशास्त्रस्य एकः प्रसिद्धः ग्रन्थः अस्ति। अयं ग्रन्थः विशेषतः जन्मपत्रिकानिर्माणे, ग्रहस्थितिज्ञाने, नक्षत्रविचारे, राशिनिर्णये, मुहूर्तनिर्णये च अत्यन्त उपयोगी मन्यते। ज्योतिर्विद्भिः अस्य ग्रन्थस्य व्यापकः प्रयोगः क्रियते। अस्मिन् ग्रन्थे ग्रहाणां स्पष्टस्थानानि, राश्यादिविचारः, नक्षत्रविभागः, तिथयः, योगाः, करणानि, संवत्सराः, अयनानि, ऋतवः, मासाः, ग्रहणकालः तथा अन्य बहवः ज्योतिषविषयाः संग्रहिताः सन्ति। एतेषां साहाय्येन ज्योतिषी जन्मकुण्डलीं निर्मातुं तथा विविधान् ज्योतिषशास्त्रविषयकविचारान् कर्तुं समर्थः भवति। बृहद् अवकराचक्रं केवलं पञ्चाङ्गीयसूचनानां सङ्ग्रहः नास्ति, अपि तु व्यावहारिकज्योतिषशास्त्रस्य महत्त्वपूर्ण आधारग्रन्थः अपि अस्ति। विद्यार्थिनः, अध्यापकाः, शोधकर्तारः, ज्योतिषविदश्च अस्य ग्रन्थस्य नियमितम् अध्ययनं कुर्वन्ति।
भारतीय ज्योतिष परंपरायां बृहदकड़ाचक्रस्य विशिष्टं स्थानम् अस्ति। कालगणनायाः, ग्रहगणितस्य, फलितज्योतिषस्य च अध्ययनाय अयं ग्रन्थः अद्यापि विश्वसनीयः तथा उपयोगी सन्दर्भग्रन्थः इति स्वीक्रियते। सम्प्रति वयम् उपसंहाररूपेण वयं वक्तुं शक्नुमः यत् अस्माकं ज्योतिषशास्त्रं भारतीयज्ञानपरम्परायाः अमूल्यं धनमस्ति। एतत् केवलं ग्रह नक्षत्राणां विचारस्य शास्त्रं न, अपितु कालज्ञानस्य, गणितस्य, खगोलविज्ञानस्य, धर्मस्य तथा लोकजीवनस्य समन्वितं विज्ञानम् अस्ति। अस्य माध्यमेन मनुष्यः कालस्य महत्त्वं ज्ञात्वा स्वकार्याणि सम्यक् प्रकारेण नियोजितुं शक्नोति। जीवनस्य प्रबन्धनं सम्यक् रूपेण कर्तुं शक्यते। ज्योतिषशास्त्रस्य अध्ययनाय अनेकाः ग्रन्थाः उपलब्धाः सन्ति। तेषु बृहदवकड़ाचक्रम् आरम्भिकाधृतॄणां कृते अत्यन्त उपयोगी तथा व्यवहारप्रधानः ग्रन्थः अस्ति। अस्य सहायेन विद्यार्थी ग्रहाणां, राशीनां, नक्षत्राणां, तिथीनां, योगानां, करणानां तथा कालगणनायाः मूलभूत ज्ञानम् आसानी से अवगन्तुं शक्नोति। ततः परं क्रमेण बृहत्पराशर होराशास्त्रं, बृहत् संहिता, फलदीपिका, जातक परिजातः इत्यादीनां ग्रन्थानाम् अध्ययनं कर्तुं समर्थो भवति। अतः प्रत्येकेन जिज्ञासुना ज्योतिषशास्त्रस्य अध्ययनं श्रद्धया, धैर्येण, गुरुपदेशेन च कर्तव्यम्। यूट्यूब खोल के ज्योतिष शास्त्र का अध्ययन नहीं करना है। कोई भी ग्रंथ पकड़ करके ज्योतिष शास्त्र का अध्ययन नहीं शुरू करना है। धैर्येण गुरुपदेशेन च कर्तव्यम्। गुरुणा तत्र सानिध्यं स्यात्, गुरुणा तत्र गुरु आज्ञा स्यात्, तत्र अध्ययने तादृशी पात्रता स्यात्। सम्यक् अध्ययनस्य अभ्यासस्य च फलस्वरूपं ज्योतिषशास्त्रं केवलं ज्ञानवृद्धिं करोति। ज्योतिषशास्त्रं न केवलं ज्ञानवृद्धिं करोति, अपितु भारतीय संस्कृतेः गाम्भीर्यं, वैज्ञानिकदृष्टिं, कालबोधं च दृढयति। अतः एव अस्य शास्त्रस्य वास्तविक महत्त्वम् अस्ति। धन्यवादाः। नमो। अहो भाग्यम् अस्माकं अत्यंत उत्कृष्टतया एव अस्माकं मध्ये ज्योतिषविषयं उपस्थापितवन्तः मान्यवैरः। वयं जानीमः नेत्रवत् एव ज्योतिषम् इति विषयः दैनन्दिनजीवने अत्यन्तम् उपादेयं वर्तते। परन्तु तस्य अनुभूतिः कथं भवेत्, तन्निमित्तं ज्ञानं कुतः स्वीकरणीयम्, एतत् सर्वम् उपादाय अद्य अस्माकं मध्ये छात्राणां मध्ये यत् ज्ञानं विकिरन्ति तदर्थं वयं उपकृताः स्मः। अतः भूरिषु धन्यवादः मान्यः। बहु शोभनं। मान्यवैराः साक्षात् देवभूमितः एव अत्र विराजन्ते। मान्यवैराणां निवासः वर्तते अस्माकं भारतस्य देवभूमि स्वरूपः वर्तते प्रदेशः हिमाचलप्रदेशः। तस्मादेव मण्डी इति जनपदं वर्तते। तत्र एव महाभागानां गृहमस्ति। वयं सर्वेपि अत्र साक्षात् देवभूमितः एव देववाणीं शृण्मः। अतः वयं सर्वेपि धन्यधन्याः एव। अस्तु, भूरिषु धन्याः मान्यवैराः। मान्यवैराणां ग्रन्थान् अपि वयं पठिष्यामः।
बहवः ग्रन्थाः सन्ति मान्यवैराणां, तेषां सम्पादनं, तेषां लेखनं, तेषां प्रकाशनं सर्वविधं कार्यं सम्पादयन्ति। अतः मान्याः सत्यमेव आदर्शस्वरूपाः वर्तन्ते। भूरिशो धन्यवादाः मान्याः, पुनरपि आगच्छन्तु, पुनरपि अस्माकम् उपरि उपकारं कुर्वन्तु इति वयं सर्वेपि इष्टकामाः। अस्तु, नमो नमः। सम्प्रति अस्माकं गुरुपादाः अत्र समासीनाः वर्तन्ते, मान्याः डॉक्टर निरञ्जन साहू महाभागाः। ये महाभागाः प्रत्येकस्मिन् रविवासरे एव अस्माकं मध्ये व्याकरणस्य ज्ञानं विकिरन्ति। अहं सादरम् अनुरोधं करोमि, कृपया व्याकरणाभ्यासपैरायं साधयन्तु मान्याः। ओम नमो नमः। नमो नमः। स्वागतम् अभिनन्दनं सर्वेषाम् अत्र स्नेहमेलने कार्यक्रमे। इदानीम् इतः पूर्वं ज्योतिषविषये वयं बहु किमपि श्रुतवन्तः। यतोहि ज्योतिष अस्माकं वेदाङ्गरूपेण अपि गण्यते। अवगतं खलु? ज्योतिषामयनं चक्षुः। बहु सम्यक्, समीचीनं, बहु सम्यक् प्रवचनम् आसीत्। कदाचित् प्रायोगिकरूपेण अपि छात्राणां कृते तत्र पञ्चाङ्गस्य सामान्यज्ञानं भवति चेत् तर्हि वयं बहु किमपि कर्तुं शक्नुमः। अद्य तिथि वार नक्षत्रं योगकरणं तत्र जन्मपतिनिर्माणम् अन्यत् सर्वम् एतत्तु अस्माभिः ज्ञातव्यमेव। एतैः उक्तमेव, भारतीयज्ञानपरम्परा इत्युक्ते एतदेव। सत्यं, समीचीनं, धन्यवादः, बहु सम्यक् आसीत्। इदानीम् अस्ति अस्माकं व्याकरणचर्चा। तत् अतः कथ्यते यद्यपि बहुनाधीशे पठपुत्र व्याकरणम्। तत्र व्याकरणं तु अधितव्यमेव। यदि ज्योतिषं चक्षुः वर्तते, मुखं व्याकरणम् इति उक्तम्। यतोहि तत्र कश्चित् किमपि वदति, वाल्मीका समलङ्करोति पुरुषं या संस्कृता धार्यते, क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं। गते रविवासरे वयं णिजन्त प्रत्ययस्य उपरि चर्चां कृतवन्तः। अद्य बहवः छात्राः सन्ति वा जनाः सन्ति, विद्वांसः वर्तन्ते। णिजन्त प्रत्ययस्य महान् प्रयोगः अस्ति। तत्र कर्ता द्वयं वर्तते। अहं गते रविवासरे उक्तवान्, एकः कर्ता, एकः भवति प्रयोजकः कर्ता। सत्यम्। अद्य एकमेव सूत्रम् अस्ति। वस्तुतः समयः अधिकः सञ्जातः, कार्यक्रमाः अपि बहवः सन्ति। तत्र सागरिका महोदय अहं चिन्तयामि अत्र अद्य आधारपुरुषमहोदयाः विराजन्ते। यदि तेषां किञ्चित् वयं तु प्रतिदिनं वदामः एव। यदि एकमेव सूत्रम् अस्ति, तथा अहं केवलं सूचयामि। ततः परं यदि समयः स्यात्, यदि ते वक्तुम् इच्छेयुः, इदानीं सन्ति इति मन्ये। अस्मि तर्हि गुरुपादानां वयं किमपि श्रोतुम् इच्छामः चेत् अस्माकं पुण्याय भवेत्। अस्तु, समीचीनं, भवन्तः वदन्तु, अहम् अस्मि। अस्माकं सौभाग्यं यत् अद्य भवतां दर्शनमपि अभवत्। अत्र बहवः जनाः अपि सुधीजनाः वर्तन्ते, अत्र छात्राः अपि वर्तन्ते। सौभाग्यं वर्तते। अस्तु, नमो नमः मान्याः, प्रणमामि। नमो नमः सर्वेभ्यः। ॐ असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। ओम शांति शांति शांति। ओम मम ध्वनि श्रूयते वा? अस्तु। अहं तु अद्य अत्यन्तं आनन्दितोऽपि अस्मि, चकितोऽपि अस्मि यत् प्रायः 11,100 भागभागिनः अद्य भागं नयन्ति अस्माकम् अस्मिन् कार्यक्रमे। तदर्थं सर्वेभ्यः भागभागिभ्यः प्रथमतः लोकभाषा प्रचारसमिति पक्षतः
कृतज्ञताम् अर्पयामि। विशेषतः अस्य कार्यक्रमस्य या अध्यक्षा अस्ति यशस्विनी अत्यन्तं विदुषी प्रोफेसर रुणिया शर्मा महोदया, पुनश्च अस्य कार्यक्रमस्य या अस्ति सचिवा संचालिका डॉक्टर सागरिका, पुनश्च कार्यक्रमस्य संयोजकः डॉक्टर विभूतिनारायणः, एते त्रयः वस्तुतः सार्ध 5 वर्षेभ्यः निरन्तरं प्रतिरविवासरं संस्कृत स्नेहमिलन कार्यक्रमं सञ्चालयन्ति इत्येव अस्माकं सर्वेषां न केवलं गौरवस्य विषयः अपितु ते तु सुतरां धन्यवादार्हाः। किन्तु सार्ध 5 वर्षपर्यन्तं निरन्तरम् अस्य कार्यक्रमस्य साफल्यार्थं यौ द्वौ अस्माकं प्रियौ अनुजौ डॉक्टर निरंजन साहू महोदय, डॉक्टर धनंजय भंज महोदय, एतौ द्वौपि सुतरां तत्र अस्माकं सर्वेषां ते धन्यवादस्य पात्राणि भवन्ति। अस्तु नाम अद्य किन्तु कार्यक्रमे मया किञ्चित् वैशिष्ट्यम् अनुभूतं। तत्र ये समाचारं पठितवन्तः, किं नाम तस्य न स्मरामि, तस्य समाचार पठनमपि अति उत्कृष्टम् आसीत्। विशेषतः किं नाम विश्वेश्वर पाण्डेय, विश्वेश्वर महोदय। अस्तु, पुनश्च अद्य एकस्य प्रमुखस्य शास्त्रस्य वेदांगस्य प्रमुखं यदस्ति एकं ज्योतिषशास्त्रमिति। ज्योतिषशास्त्रस्य उपरि अत्यन्तं स्पष्टं प्राञ्जलम् अपरं च पुंखानुपुंखं विवरणं दत्तवन्तः डॉक्टर वत्स देशराज महोदयः। महान् सन्तोषः जातः। नाम ज्योतिषशास्त्रस्य किञ्चित् सामान्यं ज्ञानं सर्वेषां बालानां मध्ये जातं स्यात् निश्चयेन। तथैव अद्य ये बालकाः बालिकाः अत्र भागं नीतवन्तः, भागं नयन्ति, ते सर्वे प्रायः अत्यन्तं नीरवतया अत्यन्तं सुष्ठुतया अस्य कार्यक्रमस्य आनन्दम् अनुभवन्ति। अतः अधिकं न वदामि, केवलं मम निवेदनद्वयमस्ति। एकं निवेदनमस्ति, भवन्तः ये केचन पठन्ति संस्कृतम् अथवा ये संस्कृतं पठित्वा डॉक्टर वत्स देशराज सदृशाः ये योग्याः सञ्जाताः, ते सुतरां भवन्तः जानन्ति, पुनरपि जानन्तु यत् वयं न तु अस्य राष्ट्रस्य सामान्य नागरिकाः, वयं सर्वे भारतवर्षस्य विशिष्टाः नागरिकाः, वयं भारतमातुः अमृतपुत्राः। संस्कृतज्ञं विहाय भारतस्य अपर कोऽपि अमृतपुत्रो नास्ति, अपर कोऽपि विशिष्ट नागरिको नास्ति। यतोहि संस्कृत भारतवर्षस्य योऽस्ति परिचयः, तस्य परिचयस्य मूलं कारणं भवति संस्कृतमेव। अतः भवन्तः ये अधुना संस्कृत परिसरे संस्कृत परिवारे भवन्तः सर्वे समागताः, भवन्तः सर्वे आत्मानं विशिष्टं चिन्तयन्तु। द्वितीयतः अस्माकं संस्कृत छात्राः वा अध्यापकाः वा अन्ये ये केपि संस्कृत परिवारस्य सदस्याः, ते कृपया श्रूयते वा? ते कृपया मनसः हीनमन्यतां त्यजन्तु। कदापि ते आत्मनि हीनमन्यतां न धारयन्तु, कदापि ते न चिन्तयन्तु अपरे सर्वे सन्ति, श्रेयांसः सन्ति, सर्वे श्रेयस्कराः सन्ति, सर्वे प्रेयस्कराः सन्ति, अहं तु संस्कृतं पठितवान् अतः अहम् अधमोऽस्मि, अहम् असहायोऽस्मि, एवं न चिन्तयन्तु। भवन्तः सर्वे मनसि दृढम् आत्मविश्वासं, दृढं संकल्पं, दृढं व्रतं नीत्वा अग्रे सरन्तु। तत्र स्वकीयं विशिष्टं परिचयं समाजे धारयन्तु, परिपोषयन्तु। सः परिचयो भवति भवतां संस्कृत संभाषणं। संस्कृत संभाषण माध्यमेन भवन्तः निश्चयेन समाजे एकं विशिष्टं शिष्टं अपरं च अभीष्टं परिचयं प्राप्स्यन्ति। तेन परिचयेन भवतां जीवनं मंगलमयं, जीवनं धन्यं,
जीवनं समृद्धं, जीवनं परिपुष्टं, जीवनं च यशस्कारकं भविष्यति इत्येव अस्माकं महान् विश्वासः। मम मम तु महान् विश्वासः। अहम् एतदर्थं महाप्रभुं जगन्नाथं प्रार्थयामि। महाप्रभु स जगन्नाथ यः अद्य ज्वरपीडितः सन् मन्दिरस्य तत्र अस्माकम् अनवसर गृहे तिष्ठति, सः यः जगन्नाथः आगामी 15 दिनाङ्के पुनः दर्शनं दास्यति। 16 दिनाङ्के रथयात्रा रथेषु उपविश्य समग्रं पुरीनगरं भ्रमिष्यति। तस्य जगन्नाथस्य कृते वयं प्रार्थनां कुर्मः। भवतां सर्वेषां मङ्गलं भवतु। ॐ नीलाचलनिवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। ओम स्वस्ति स्वस्ति स्वस्ति। ओम शांति शांति शांति। ओम नमो नमः। भूरिशो धन्यवादाः मान्याः। बहु उत्तमम्। वस्तुतः मान्यवैराः एव वटवृक्षरूपेण अस्माकं सर्वेषां कृते छत्रछायां प्रददन्ति। महाभागाः एव जनककल्पाः अस्माकं लोकभाषाप्रचारसमितेः अद्य वयं परिचयं प्राप्तवन्तः। अतः महाभागानां सान्निध्यत्व एव अस्माकं कार्यक्रमः फलीभूताः। कार्यक्रमाः ये भवन्ति सर्वाः एव सर्वे कार्यक्रमाः एव फलीभूताः भवन्ति। अतः वयं सर्वेपि धन्यधन्याः। महाभागानाम् आशीर्वचनं प्राप्नुमः, निर्देशनमपि अस्ति। अतः वयं तदैव पालयामः इति। ओम नमो नमः। सम्प्रति व्याकरणाभ्यासं प्रति गच्छामः। नमो नमः। नमो नमः मान्याः। बहुदिनात् परं दर्शनं भवति, अतीव नमो नमः मान्याः। नमो नमः। बहुदिनेभ्यः दर्शनं तु बहुदिनेभ्यः अस्ति। युयस्य मनसि अस्ति दूरस्थोऽपि समीपस्थः। युयस्य मनसि नास्ति समीपस्थोऽपि दूरस्थः। ते तु अस्माकं हृदि एव सन्ति। सत्यं सौभाग्यं। सर्वं तु भवतां कृपया एव, आशीषा एव। वस्तुतः येन वयं सर्वे सदानन्दाः दीक्षिताश्च। नहीं सत्यं समीचीनं। वस्तुतः समयः अपि सञ्जातः। अहं तु एकं श्लोकं श्रावयामि, ततः परम् अन्येपि कार्यक्रमाः सन्ति। प्रायः इदानीं 10:00 जातमेव। व्याकरणविषये कदाचित् प्रारम्भः क्रियते चेत् तद् दीर्घं चलति। पश्यतु, एकः श्लोकः अस्ति, प्रायः छात्राः जानीयुः। अहो केन दृशी बुद्धि अस्ति, बुद्ध नहीं बुद्धि। ओ केन दृशी बुद्धिर दारुणा तव निर्मिता त्रिगुणा श्रूयते बुद्धिर न तु दारु मयि कोचित्। अवगतम्? अत्र कदाचिदपि दारु शब्दस्य अर्थद्वयमपि आगच्छति। केनचित् अत्र प्रश्नः कृतः। किं प्रश्नं पृच्छति? अहो केन ईदृशी दारुणा बुद्धि तव निर्मिता। दारुणा इत्युक्ते को अर्थः? दारु। यथा वयं तत्र पठामः खलु, तादर्थे चतुर्थी मध्ये एक तत्र उदाहरणम् आगच्छति। किम्? युपाय दारु। दारु इति को अर्थः? काष्ठम्। काष्ठम्। अत्र केनचित् पृष्टं केन ईदृशी दारुणा बुद्धि तव निर्मिता। परन्तु अस्माभिः श्रूयते बुद्धि तु त्रिगुणा भवति। अवगतम्? बुद्धि तु ते त्रिगुणा अस्ति। त्रिगुणा इति किं? सत्त्वस्वरूपाः, रजस्वरूपाः स्वरूपः, पुनरपि तत्र तमस्वरूपः। एवं तु त्रिगुणा बुद्धि श्रूयते न दारुमयि कोचित्। कुत्रापि दारुमयि न श्रूयते। परन्तु अत्र दारु इति अन्यदपि अर्थः आगच्छति। कः दारु ब्रह्म वर्तते अस्माकं संसारे? कः देवः? श्री जगन्नाथ। जगन्नाथ। वस्तुतः न कश्चित् देवः ज्वरपीडितः भवति वा किमपि भवति। एतत्तु लीला अस्ति इति वयं ज्ञातुं शक्नुमः।
तत्र एकः बुद्धि कदाचित् दारुमयी न भवेत्, अवगतं? लकड़ी बुद्धि, ठूंठ बुद्धि कहते हैं ना, ठूंठ बुद्धि, तदेव अत्र वर्णिता अस्ति। सम्यक् एकं सूत्रं वर्तते, पश्यन्तु। गति बुद्धि प्रत्यवसानार्थ कर्मा कर्मकाणा मणि कर्ता सणौ। एतत् सूत्रं वस्तुतः महत्वपूर्णं वर्तते। कदाचित् तत्र साक्षात्कारेपि अयं प्रश्नः आगच्छति। जाने छात्राः खलु, श्रुतं जानन्ति? अत्र कति अस्ति गत्यर्थकानां बुद्ध्यर्थकानां इत्युक्ते बुद्धि इत्युक्ते ज्ञानार्थकानां, भक्षणार्थकानां, शब्दकर्मकाणां, पुनः अकर्मकधातूनां कति अभवन्? 1 2 3 4 5 अण्यन्तकर्तरी। अण्यन्तकर्तरी इत्युक्ते सामान्य, यत्र णिजन्त प्रयोगः न भवति। णिजन्त इत्युक्ते चोरयति, चुरादिगणीय धातवः भवन्ति खलु, ते भवन्ति अण्यन्त। अण्यन्त इत्युक्ते सामान्यं। पठति पुनः णिजन्त भवति चेत् किं भवति? ण्यन्त पाठयति। एतेषु पंचसु गत्यर्थेषु, ज्ञानार्थेषु, भक्षणार्थेषु, शब्दकर्मेषु, पुनः अकर्म धातुषु अण्यन्त अवस्थायां यः कर्ता वर्तते, अण्यन्त अवस्थायां स किं भवति? कर्मवाच्ये भवति। अवगतम्? अत्र पश्यतु, कदाचित् तृतीया विभक्ति अपि भवति। तत्र कर्ता कर्तृपदं द्वयम् अस्ति। धातु इत्युक्ते गमनार्थक धातु, अण्यन्त इत्युक्ते सामान्यं गच्छति। णिच् प्रत्यय यत्र न भवति, प्रायः सर्वे अवगच्छेयुः। यदि हम सामान्य प्रयोग जो करते हैं उसको कहते हैं अण्यन्त, न अण्यन्त, अण्यन्त। णिच् प्रत्यय यत्र न भवति। यत्र तदे सेवकः ग्रामं गच्छति। अत्र सेवकः किं? सेवक इत्युक्ते प्रयोज्यकर्ता, स्वतन्त्रकर्ता अस्ति। अवगतं? सेवकाः ग्रामं गच्छति, अतः सेवकः कर्ता। अत्र स्वामी प्रेरयति, स्वामी प्रेरयति, तर्हि किं भवति? स्वामी सेवकं ग्रामं गमयति। गच्छति जाता है, गमयति, प्रेषयति। यदा निजन्तकर्ता भवति चेत् जो प्रयोज्य कर्म वर्तते तत्र किं भवति? ण्यन्तावस्थायां कर्म भवति। स्पष्टं? सेवकः ग्रामं गच्छति, स्वामी सेवकं ग्रामं गमयति। अत्र स्वामी किं पदं? प्रयोजककर्ता। सेवकं किं? प्रयोज्य कर्म। ग्रामम् इत्युक्ते तत्र कर्म एव, किम्? ईप्सिततमं कर्म। ईप्सिततमं कर्म भवति ग्रामं, सेवकं प्रयोज्य कर्म, स्वामी भवति किं? प्रयोज्य कर्ता। इत्यत्र भिन्न भिन्न कर्तृद्वयं, भिन्न भिन्न कर्मद्वयं च। गच्छति इत्यस्य कर्ता सेवकः गच्छति, गच्छति इत्यस्य कर्ता कः? सेवकः। गमयति इत्यस्य कर्ता कः? स्वामी। स्वामी। गच्छति इत्यस्य कर्म ग्रामं, गमयति इत्यस्य कर्म कः? सेवकम्। अण्यन्त धातूनां कर्ता प्रयोज्यकर्ता भवति। अण्यन्त धातूनां कर्ता किं भवति? प्रयोजककर्ता। एवम् अत्र अस्ति। अत्र प्रायः पुनः आगामि रविवासरे वयं पुनः चर्चां करिष्यामः अस्मिन् विषये। अद्य समयः सञ्जातः, पुनः रसप्रश्नाः अपि सन्ति, अन्येपि कार्यक्रमाः सन्ति। धन्यवादाः। नमो नमः। भूरिषु धन्यवादाः मान्याः। यद्यपि संक्षेपेण अद्य व्याकरणाभ्यासः पैडायः सम्पाद्यते, परन्तु किञ्चित् अमृतं तु एव बिन्दुवदेव मिलति चेत् तदपि कार्यकरी भवति, तदर्थं वयं सर्वेपि उपकृताः। भूरिषु धन्यवादाः मान्याः।
अस्तु, सम्प्रति श्लोकावृत्तिः इति पैरायः वर्तते। अस्मिन् पैराये अस्माकं मध्ये अत्र श्लोकपाठाय उपस्थिता अस्ति सुश्रीः पल्लवी पल्लू महोदया। अहम् अनुरोधं करोमि, कृपया स्वपैरायं साधयतु। ओम नमो नमः। एषः अपि देवभूमितः अस्ति, हिमाचलप्रदेशतः। नमो नमो गुरुजी। सर्वेभ्यः नमस्कारः। महोदय, ध्वनि श्रूयते वा सम्यक्तया? आमां, श्रूयते। सर्वेभ्यः नमस्कारः। अहमस्मि पल्लवी। अधुना अहं नीतिशतकस्य ग्रन्थस्य श्लोकान् श्रावयामि। येषां न विद्या न तपो न दानं न ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुविकारभूता मनुष्यरूपेण मृगाश्चरन्ति। यदा किञ्चिद्योऽहम् द्विजैव मन्दादः समभवम् तदा सर्वज्ञोऽस्मीत्य भवदवलिप्तं मम मनः। यदा किञ्चित् बुधजनसकाशादवगतं तदा मूर्खोऽस्मीति ज्वर इव मन्दो मे व्यपगतः। व्यालम्बालमृणालतन्तुभिरसौ रोद्धुं समूजृम्भते छेतुं वज्रमणिं शिरीषकुसुमां प्रान्तेन सन्ध्यते। माधुर्यं मधुबिन्दुना रचयितुं क्षाराम्बुधेरिहते नेतुं वाञ्छति यः खलान् पथि सतां सूक्तैः सुधास्यन्दिभिः। शिरः शार्वं स्वर्गात् पतति शिरस्तच्छितिधरं महीध्रादृतुङ्गा दवनिभवनेश्चापि जलधिम् अधोधो गङ्गेयं पदमुपगतास्तोकमथवां विवेकभ्रष्टानां भवति विनिपातः शतमुखः। धन्यवादः। नमो नमः। बहु उत्तमं, बहु शोभनं। छन्दसा एव यदा श्लोकपाठः भवति तदा इतोपि रुचिकरः भवति, श्रुतिकरः भवति। अस्तु, बहु उत्तमं। गुरुवैरः वक्तुम् इच्छन्ति किमपि? निरञ्जन गुरुवैरः। बहु सम्यक् पठितवती। एषा तु प्रतिदिनम् इदानीम् अस्माकं नेट् कक्षायाः पाठ्यक्रमः चलति। एषा तु बुद्धिमती वर्तते, बहु सम्यक् अस्ति। उत्तराणि प्रयच्छति, व्याकरणज्ञानमपि बहु सम्यक् अस्ति, सम्यक् गायति। अस्माकं तु आशीर्वादः अस्ति एषा कदाचित् आचार्या भवेत्। बहु सम्यक्, समीचीनं। पल्लवी तु योग्या अस्ति, सत्यं। धन्यवादः। अस्माकं सर्वेषां प्रिया छात्रा वर्तते। अस्तु, बहु शोभनं। धन्यवादः। इदानीं आगच्छामः रसप्रश्नानां कृते। अत्र पैरायः विद्यते भिन्नतया। रसप्रश्नपरिचालकाः भवन्ति अस्माकं सर्वेषां श्रद्धास्पदाः, सर्वेषां मान्याः पूज्याः डॉक्टर धनञ्जय भञ्ज महाभागाः सूरततः अत्र एव प्रविष्टाः वर्तन्ते। अहं सविनयम् अनुरोधं करोमि, मान्याः कृपया स्वपैरायं साधयन्तु इति। ओम नमो नमः। नमो नमः। श्रूयते खलु? श्रूयते मण्डः। भवतु।
समय संजातः अतः साक्षात् रसप्रश्नप्रकरणे प्रविशामः। प्रथमः प्रश्नः आगच्छति वैदिकप्रश्नः, यतोहि अखिलभारतीयवैदिकगणस्य अध्यक्षः अधुना अतिथि, अतः वैदिकप्रश्नेन प्रारभ्यते। प्रथमः प्रश्नः आगच्छति तत्त्वमसि इति महावाक्यं सर्वे जानन्ति। कस्मात् उपनिषदः आनीतः तत्त्वमसि? छान्दोग्योपनिषद। छान्दोग्योपनिषत्, आम्। तत्रैव तत्त्वमसि वाक्यं तु क्षुद्रं लघु, परन्तु अर्थ तु महत्वपूर्णं भवतु। छान्दोग्योपनिषत्। पुनश्च आगच्छति अपरः प्रश्नः उदयसुन्दरी कथा। उदयसुन्दरी कथा अस्य कवि अथवा कथाकारः अथवा रचनाकारः कः? धनपालः, विद्यापतिः, सोढ्ढलः? उदयसुन्दरी कथा अस्य रचनाकारः विद्यापति, धनपालः अथवा सोढ्ढलः भवतु। तत्र सोढ्ढलः। छात्राणां कृते अधुना तु शताधिकाः सन्ति। सोढ्ढलः। व्याकरणस्य अध्ययनं किमर्थं करणीयं? पतञ्जलि किं कथयति? पतञ्जलेः मतानुसारं किं प्रयोजनं व्याकरणस्य अध्ययनार्थं? किं मूलं प्रयोजनं? रक्षार्थं व्याकरणम् अध्येतव्यम्। पुनः कथयन्तु। वेदानां रक्षार्थं व्याकरणम् आम्, अध्येतव्यम्। वेदानां रक्षणार्थं। प्राचीनभारतस्य न तु भारतस्य, समग्र विश्वस्य वैश्विकसम्पत्ति वेदाः। तेषां ज्ञानराशि अस्माकं कृते अत्यन्त आवश्यक। अतः वेदानां रक्षणार्थं व्याकरणस्य अध्ययनम् अत्यन्तं प्रयोजनम् आवश्यकम्। नैगमकाण्डं। नैगमकाण्डं सर्वे शृण्वन्ति। निगम सर्वे जानन्ति आगम। अत्र शब्दः आगच्छति नैगमकाण्डं। कस्मिन् ग्रन्थे वर्तते? बौधायन धर्मसूत्रे, निरुक्ते, निरुक्ते। आम् आम्। ऋग्वेदे यदि ज्ञानस्य चर्चा भवति, आम्, ऋग्वेदे यत्र ज्ञानं भवति, यजुर्वेदे यत्र कर्मणः चर्चा भवति, तर्हि सामवेदे कस्य उपरि चर्चा भवति? ऋग्वेद ज्ञानाय, विकल्पस्थाने विद्यते उपासना। उपासना। आम्, उपासना। आम्, निरञ्जनं भ्रातामहाभागाः समीचीन उत्तरं। मेषराशि ज्योतिषशास्त्रोपरि सविशद चर्चा जाता। मेषराशि अस्य स्वामी कः? मेषवृश्चिकयोर्भौमः। भौमः। भौमः। भौमस्य पर्याय नाम किं जानन्ति वा? मंगल। कथयन्तु। मंगल। भौमवासरः, मंगलवासरः भवति। कस्य वेदस्य अपरं नाम ब्रह्मवेदः? चतुर्षु वेदेषु ब्रह्मवेदः इति अपि नाम्ना जायते। अथर्ववेदः भवतु। अधुना लौकिकसाहित्ये आज्ञा गुरूणां हि अविचारणीया कस्मिन् पुस्तके आगच्छति? कालिदासस्य एकस्मिन् पुस्तके आज्ञा गुरूणां हि अविचारणीया। गुरूणाम् आज्ञा आदेशः सर्वथा नतमस्तकः सन् स्वीकरणीयः। आज्ञायाः अवज्ञा न कर्तव्या, यतोहि वरिष्ठाः ज्येष्ठाः गुरवः कथयन्ति विना विचारं विना स्वीकरणीया आज्ञा। उक्ति भवति आज्ञा गुरूणां हि अविचारणीया। कालिदासस्य कस्मिन् ग्रन्थे भवतु? रघुवंशे।
यदि अहिंसा परम धर्म महाभारतात् आगच्छति तर्हि आचारः परम धर्म कस्मात् पुस्तकात्? महाभारते लिखितम् अहिंसा परम धर्म न मनुस्मृति आचारो परम धर्म न नीतिशतकम् मनुस्मृतिः मनुस्मृतिः समीचीनं भवतु। रसापकर्षकाः दोषाः रसस्य उपस्थापनकाले ये बाधकाः भवन्ति अपकर्षकाः भवन्ति ते दोषाः इति कः वदति? वामन, विश्वनाथ, विश्वनाथः मम्मटः, भरतः? आचार्य विश्वनाथः मम्मटः समीचीनं, न विश्वनाथः तु मम्मटः। रसापकर्षकाः दोषाः भवतु। सौन्दर्यम् अलङ्कारः रसापकर्षका दोषास्तु कायिकदर्पणस्य वर्तते विश्वनाथस्य एवं दोषा तस्य तत्र, अपकर्षकाः परन्तु काव्यप्रकाश कथयति मुख्यार्थ हतिर्दोषः। अच्छा भवतु तर्हि विश्वनाथः, क्षम्यतां विश्वनाथः भवतु। उत्कर्ष हेतवः प्रोक्ता गुणालंकार रीतयः दोषा तस्य अपकर्षकाः। कर्षकाः आम् आम् धन्यवादः। सौन्दर्यम् अलङ्कारः इति कः प्रतिपादयति? भामः, रूयकः, रुद्रटः, वामनः। अलङ्कार नाम सौन्दर्यं, काव्यिक सौन्दर्यम् अलङ्कारः कः कथयति? एषः भवति वामनः। वामनः भवतु। तत्र रूपकं भवति, प्रकरणं भवति, नाटकम् आख्यायिका भवति, भाण अपि भवति। एकस्मिन् भाणे अंकानां संख्या कति? कति अंकात्मक भाण? पंच केवलम् एकः अंकः, द्वौ अंकौ, त्रयः अंकः, एकः अंकः। आम् आम्। जीवेम शरदः शतं कस्मिन् वेदे? जीवेम शरदः शतं प्रायतः संस्कृतज्ञाः ऑटोग्राफ साक्षरकाले एतत् लिखन्ति। जीवेम शरदः शतं कस्मात् वेदात् आनीतम्? मुण्डकोपनिषत् यजुर्वेदः। शुक्ल यजुर्वेद। आम् भवेत्। अहं न जानामि शुक्ल, परन्तु यजुर्वेद इति उत्तरं भवतु। शुक्ल यजुर्वेदम्। अग्रे सर्गश्च प्रतिसर्गश्च इति श्लोकं विद्यते। तत्र पुराणस्य लक्षण पञ्चलक्षणम्। अत्र प्रतिसर्गः, सर्गश्च प्रतिसर्गश्च, प्रतिसर्गः अस्य कः अर्थः? प्रलय प्रलय प्रलयः प्रलयः। आम्। चार्वाक मुनि चार्वाक नास्तिक दर्शनस्य प्रणेता। तस्य मते कस्य अस्तित्वं नास्ति? वायोः, जलस्य, तेजसः अथवा आकाशस्य? आकाश आकाश आकाश। चार्वाकस्य मते आकाश नाम किमपि नास्ति। भवतु भवतु। अग्रे गमिष्यामः। उज्ज्वल नीलमणि इति किं भूतः ग्रन्थः? पौराणिकः, वैदिक, सामान्य लौकिक काव्यशास्त्रम् अथवा अलङ्कार ग्रन्थः? उज्ज्वल नीलमणि पुराण ग्रन्थः वा? न पौराणिकः अपितु अलङ्कार शास्त्र, अलङ्कार ग्रन्थ, अलङ्कार ग्रन्थ। उज्ज्वल नीलमणि अर्वाचीन ग्रन्थ, बालालङ्कारः उज्ज्वल नीलमणि इति भवतु। आचार कुशलः इति समस्तपदं विद्यते। अस्य समासः अत्र कः? आचार कुशलः। कः समासः? तत्पुरुष समासः भविष्यति। तत्र विभक्ति अनुसारं तृतीया, तृतीया, षष्ठी, पंचमी, सप्तमी। सप्तमी सप्तमी तत्पुरुष। सप्तमी। परन्तु अत्र उत्तरस्थाने तृतीया इति लिखितमस्ति। आचार्येण कुशलः। समीचीनं वा?
कुशल किं? चतुर्विंशति कर्म सप्तमी कर्मणि कुशलः कर्म कुशल न एतद् वा? आचार्य आचार्य अथवा आचार्येण व्यवहारेण आचारे अत्र आचारेण लक्षणः कुशलः तर्हि तृतीया तत्पुरुषः न कुशल इति तत्र उभयत्र भवति। कुशल दक्ष सौंड सप्तमी वीर विभक्तिः क्षम भवति। सक्षम इति सप्तमी। सप्तमी भी भवति कर्मणि कुशलः कर्म कुशलः आचारे तत्र सप्तमेव निश्चितम्। आचार्य कुशलः आचार इति भवति। अत्र उत्तरस्थाने तृतीया इति लिखितमस्ति। भवतु। उत्प्रेक्ष्य अलङ्कार इत्यत्र उत्प्रेक्ष्य शब्दस्य कः अर्थः? साधारण धर्मः कः इति ऊहनम् अथवा इदं किं वा तत् किं वा इति शंका, ऊर्ध्व प्रेक्षणम् उपरि प्रेक्षणम् अथवा संभावना। संभावना सिंपली केवलं संभावना। उत्प्रेक्षा नाम संभावना। भवतु। महर्षे कण्वस्य आश्रमस्थलं कुत्र आसीत्? गंगा तटे, गौतमी तटे, मालिनी तटे अथवा यमुना तटे? कण्व मुनि तस्य आश्रम कुत्र आसीत्? मालिनी मालिनी तटे। भवतु। वेदांत सारे आदौ कस्य लक्षणं विद्यते? संबंध, विषय, अधिकारी, प्रयोजन। अधिकारी। तर्हि अन्तिमः प्रश्नः आगच्छति। अधुना भगिनी सूचयति परीक्षान्तरे महावाक्य चतुष्टयं कस्मिन् दर्शने सूचितम्? वेदान्ते अथवा अद्वैते? अद्वैतवादे? वेदान्ते अद्वैते अपि वेदान्ते अपि उभौ। आम् उभौ। भवतु। प्रश्नाः तु अनेके आसन् परन्तु समयः सञ्जातः। अग्रिमे रविवासरे अवशिष्टाः प्रश्नाः आगमिष्यन्ति। तावत् पर्यन्तम् अग्रे सारयन्तु कार्याणि। नमो नमः। नमो नमः। भंज महोदय आम् कथयन्तु। तत्र आचार श्लक्षण अपि एकं पदम् अस्ति। श्लक्षण इत्युक्ते तालु। आचार श्लक्षण इति तत्र तृतीया तत्पुरुषः भवति। आचार्येण श्लक्षण मतलब आचार से जो साफ है, अच्छा व्यवहार से साफ होगा ना, उसको कहते हैं आचार श्लक्षण। श्लक्षण इत्युक्ते तालु, आधा तालु, स ल क्ष श्लक्षण। अच्छा आम् तत्रापि तद् सूत्रमस्ति। पूर्व सदृश समान अर्ध कलह निपुण विश्व श्लक्षणै, इनके साथ तृतीया तत्पुरुष समास होता है। परंतु कुशलो भवति चेत् कदाचित् सप्तमी भवेत्। धन्यवादः। न तु मम परन्तु सर्वेषां त्रुटिमार्जनं ज्ञानवर्धनं सञ्जातं भवतु। नमो नमः। भूरिश धन्यवादाः मह्यः। क्षमामि याचे वस्तुतः अस्माकम् एकादशतः पुनरपि कक्षा प्रचलति। ततः पूर्वं मम पाककार्यादिकं सर्वं समापनीयम्। अतः किञ्चित् शीघ्रता इति अस्ति, अनुरोधः वर्तते। चिन्ता नास्ति भवतु। अधुना तत्र अस्माकं मार्गदर्शनमिति पैरायः विद्यते। अस्मिन् पैराये अस्माकं मार्गदर्शिकारूपेण अत्र समुपस्थिताः भवन्ति, विराजन्ते मान्याः प्रोफेसर् रुणिमा शर्मा महाभागाः। यासां महाभागानां अध्यक्षेण एव अत्र कार्यक्रमः सुचारुतया एव परिचाल्यते। अधुना अहम् अनुरोधं करोमि, कृपया अत्यन्त संक्षेपेण एव स्वपैरायं साधयन्तु मान्याः। ओम नमो नमः। नमो नमः। श्रूयते वा? आमां श्रूयते मान्याः। सर्वमतीव सुन्दरं भवति। सर्वाभ्यः च मत्पक्षतः प्रणामं ज्ञापयामि। अस्माकं कृते अद्य अतीव सौभाग्यपूर्णदिवसः। प्रथमतः अस्माकम् आधारपुरुषवर्याणाम् अस्माकं गुरुपादानां
डॉक्टर सदानंद दीक्षित महाभागानां दर्शनं भवति तेषां मुखारविन्दात् आशीषं अस्माभिः प्राप्नुमः अतएव तेभ्यः महाभागेभ्यः प्रणामं निवेदयामि। अस्माकं स्नेहमिलन कार्यक्रमे मुख्यातिथिरूपेण विराजमानाः सन्ति मान्याः वत्सराज शर्मा महाभागाः। महाभागानाम् उपस्थितिः अस्माकं कृते गौरवाय एव आनन्दस्य विषयः। तथैव अस्माकं गुरुपदाः मान्याः व्याकरणाभ्यास प्रसंगे विराजमानाः सन्ति मान्याः डॉक्टर निरंजन साहू महाभागाः। महाभागानां कृते प्रणामं कृतज्ञतां निवेदयामि। तथैव रसप्रश्न प्रसंगे अस्माकं मध्ये विराजमानाः सन्ति डॉक्टर धनंजय भंज महाभागाः। महाभागानां कृते अपि प्रणामं कृतज्ञतां निवेदयामि। तथैव अस्माकं ये राष्ट्रीय महासचिववर्याः येषां परिचालनेन अस्माकं स्नेहमिलन कार्यक्रमः अतीव सुन्दररूपेण उपस्थापितः भवति तेभ्यः महाभागेभ्यः कृतज्ञतां निवेदयामि। अस्माकं या सञ्चालिकाः महाभागाः यस्यां सुललितस्वरेण नैपुण्येन अस्माकं स्नेहमिलन कार्यक्रमः अतीव सुन्दरतया प्रचलन् अस्ति अतएव ताभ्यः कृतज्ञतां स्नेहाञ्जलिं निवेदयामि। अस्माकं कृते अद्य अतीव आनन्दस्य विषयः यत् अस्माकं स्नेहमिलन कार्यक्रमे अद्य शताधिकाः जनाः संयुक्ताः सन्ति। अस्माकं कृते अतीव स्मरणीयः दिवसः अतएव तेषां सर्वेषां कृते स्नेहाञ्जलिं कृतज्ञतां निवेदयामि। कुतः भवतां सर्वेषां सहयोगेन शुभेच्छया एव अस्माकं स्नेहमिलन कार्यक्रमः एवं प्रति रविवासरम् एवं प्रकारेण अतीव सुन्दरतया प्रचलन् अस्ति। उत्साहः भवतां सर्वेषाम् उपस्थितिः अस्माकं कृते आनन्दस्य विषयः। छात्राणां भागग्रहणमपि अतीव सुन्दरं भवति। गीतमस्ति पायल दास महाभागः अतीव सुन्दरतया गीतमस्ति। श्लोकावृत्ति प्रसंगे या पल्लवी पल्लव महाभागः अस्माकं कृते सुपरिचिता एव अतएव कृतज्ञतां निवेदयामि। कथाकथनमपि अतीव संक्षिप्तरूपेण अतीव स्वयं प्रज्ञा महारणा महाभागया उपस्थापिता भवति एवं समाचारपठनं तु अतीव सुन्दरं भवति। विश्वेश्वर पाण्डेय महाभागेन अतीव सुन्दरतया उपस्थापितं भवति एवं सर्वं कार्यं सङ्कल्पमन्त्र अपि राक्षसा परवीन एवं अतीव सुन्दरतया सर्वम् उपस्थापितं भवति। अन्यत् किमपि नास्ति। विशेषरूपेण अस्माकं गुरुपादानां डॉक्टर सदानंद दीक्षित महाभागानां कृते श्रद्धापूर्वकं प्रणामं निवेदयामि। अस्माकं मुख्यातिथिवर्याः ज्योतिषशास्त्रे निपुणाः तेषां ज्योतिषशास्त्रविषये बहु सारगर्भं वचनं कथितमस्ति अतएव तेषां कृते धन्यवादं कृतज्ञतां निवेदयामि। अस्मत्सु पुनरपि तेषां दर्शनं भवेत् मार्गदर्शनं भवेत् अस्माकं कृते आनन्दस्य विषयः एवं बहवः जनाः सुपरिचिताः सन्ति। गतिकृष्णपाणिग्राही महाभागस्य स्वरः श्रूयते। डॉक्टर प्रकाश चंद्र मिश्र महाभागानामपि स्वरः श्रूयते। एवं प्रकारेण सर्वेभ्यः सर्वाभ्यः च अस्माकं पक्षतः कृतज्ञतां निवेदयामि। भाषया वक्तुं न शक्यते कुतः रविवासरीये दिवसे सर्वेषां बहूनि कार्याणि सन्ति
समयस्य अभावः भवति तथापि संस्कृतस्य कृते भवताम् एषः त्यागः एषः संयोगः अस्माकं कृते उत्साहस्य विषयः अनुप्रेरणायाः विषयः पुनरपि सर्वेभ्यः कृतज्ञतां निवेदयामि येषां नामोल्लेखनं मया न क्रियते तेषां कृते क्षमां याचे अन्यत् किमपि नास्ति भवतां सर्वेषां मार्गदर्शनेन उत्साहेन स्नेहेन एव अस्माकं स्नेहमिलनकार्यक्रमः आगामि रविवासरे पुनरपि एवं प्रकारेण भवेत् इति काम्यते अधिकं नास्ति समयः सञ्जात एव सर्वेभ्यः पुनरपि धन्यवादं विज्ञापयामि नमो नमः अस्तु भूरिशो धन्यवादाः मान्याः भवतीनां कृतेपि व्यस्तमयं जीवनमस्ति तथापि बहुतवम् अत्र आगत्य स्वदायित्वं पालयन्ति प्रत्येकस्मिन् रविवासरे तदर्थं भूरिशो धन्यवादाः मान्याः उपकृताः वयं सम्प्रति सम्पूर्तिपैरायः विद्यते अस्मिन् पैराय शान्तिपाठः अस्ति अतः शान्तिपाठाय अहम् आह्वयामि सुश्री राजलक्ष्मी नायक महोदयं कृपया शान्तिपाठेन कार्यक्रमस्य सम्पूर्तिं साधयतु इति ओम नमो नमः। नमो नमः सर्वेभ्यः। मम नाम राजलक्ष्मी नायक। अहम् अधुना शान्तिपाठं करिष्यामि। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। नमो नमः सर्वेभ्यः धन्यवादः। नमो नमः धन्यवादाः। अद्य कार्यक्रमः अत्यन्त उत्कृष्टतया एव सञ्जातः तदर्थं सर्वेषां कृते एकतन्त्रेण विशेषतया अस्माकं मुख्यातिथिवैराः अत्र समागताः आसमयम् अत्र स्थित्वा अस्माकं निमित्तं प्रेरणां प्रददति तदर्थम् अहं धन्यवादम् अर्पयामि। अस्माकं गुरुवैराः सन्ति विशेषतया अद्य अत्यन्त अस्माकं कृते आशीर्वादस्वरूपम् अस्ति। अस्माकं जनककल्पाः अत्र समासीनाः भवन्ति अस्माकं निमित्तं अत्र आगत्य आशीर्वचनैः उपकृतवन्तः तदर्थं धन्यवादं वितनोमि। वयं सर्वेपि कृतकृत्याः एव प्रकारेण संस्कृतस्य स्नेहमिलनकार्यक्रमः प्रत्येकस्मिन् रविवासरे स्नेहमयं भवतु तदर्थं पुनरपि वयम् आगमिष्यामः। आगामिनि रविवासरे पुनर्मेलनाय शुभमस्तु शुभं मङ्गलं शुभं दिनमिदम् ओम धन्यवादः। नमो नमः धन्यवादः। नमो नमः सर्वं शुभमस्तु सर्वेषां मङ्गलमस्तु। निरञ्जन नमो नमः। हाँ दिनं सुदिनं भगिन्या स्वागतं। हरि ओम् हरि ओम्। हरि ओम्।